नमस्कार मित्राणि, शुभसन्ध्या। OSSTT परीक्षा प्रायः सर्वेषां समीचीनम् अभवत् इति चिन्तयामि। सम्प्रति अग्रे अपि CHT परीक्षा कान्ट्राक्ट् हैस्कूल् टीचर् 20-22 निमित्तमपि अस्माकं सिद्धता करणीयमेव। अद्य वयम् एकस्मिन् सत्रे पुनश्च केचन प्रश्नानाम् अभ्यासं कुर्मः। पुनरेकवारमपि ये विषयाः अपि सन्ति तेषामपि एकवारं परिचर्चामपि आरम्भं कुर्मः एव। अद्य प्रारम्भं कुर्मः एव। 30 प्रश्नाः सन्ति, महत्त्वपूर्णप्रश्नाः सन्ति एव। प्रथमः प्रश्नः अस्ति, अध्यापकस्य वास्तविकं कार्यं किं स्यात्? प्रश्नमेवम् अस्ति, अध्यापकस्य वास्तविकं कार्यं किं स्यात्? परीक्षासु छात्राणाम् उत्तराणां केवलं मूल्याङ्कनं करणीयं वा? शिक्षकम् आहरणमेव? अथवा छात्राणाम् अनुशासनहीनतायाः नियन्त्रणं, छात्रप्रतिभायाः यथासाध्यं विकाससम्पादनम्? अत्यंत सरलः एव प्रश्नः अस्ति, अत्र संशयः नास्ति। एकस्य शिक्षकस्य किं दायित्वम् अस्ति इति पृच्छति अत्र प्रश्ने। परीक्षासु केवलम् उत्तराणां मूल्याङ्कनं करणीयम् एतत् तु कदापि न भवति। केवलं शिक्षकाणाम् आहरणं तदपि कदापि न भवति। छात्राणाम् अनुशासनहीनतायाः नियन्त्रणं, छात्राः यदि अनुशासनं विस्मरन्ति चेत् तान् अनुशासनं करणीयम् एतदपि न भवति। सम्यक् उत्तरं यदि पश्यामः, छात्रस्य प्रतिभायाः यथासाध्यं विकासं, छात्राः यथा नाम छात्राणां विकासः यथा भविष्यति तदर्थं तस्य चिन्तनं करणीयं, तस्य मुख्यं दायित्वं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कवितापाठनसमये किं सर्वाधिकं महत्त्वपूर्णं? यदा वयं कविता पाठयामः तस्मिन् समये अस्माकं मुख्यं लक्ष्यं किं? श्लोक अथवा कविता पद्यपाठनस्य अस्माकं मूललक्ष्यं किं भवति? विषयम् उक्तवान् आसम्, रस अवबोधप्राप्तिः इति। तथैव अत्रापि विकल्पे पृच्छति, प्रत्येकं कविताया एकं निश्चितः अर्थः अस्ति, तदस्माकं तत्र महत्त्वं भवेद् वा? कवितानाम् एकाधिकाः अर्थाः सन्ति, कविताः सामाजिकविषयाणाम् उपरि दृष्टिपातं करोति, कविताः भावात्मकविषयान् स्पृशति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कवितापाठसमये अस्माकं सर्वाधिकमहत्त्वपूर्णं कार्यं किम्? अस्माकं सर्वाधिकमहत्त्वं कुत्र भवेत्? अत्र समीचीनम् उत्तरं भवति प्रथम विकल्प एव। प्रत्येकं कवितायाः एकं महत् निश्चितम् अर्थं भवति वा अर्थः अस्ति, तत्रैव अस्माकं सर्वदा ध्यानं स्थापनीयमेव। यदा कदा वयं कवितां पाठयामः तस्मिन् समये अस्माकं ध्यानं सर्वदा भवेत्। प्रत्येककवितायाः एकं निश्चितम् अर्थं भवति। यथा मेघदूतं यदि भवन्तः पद्यं पश्यति चेत् तत्र मेघदूते भिन्नं चिन्तनम् अस्ति, तत्र अस्माकमेव ध्यानं सर्वदा भवेत् एव। अन्य विकल्पानां विषये सामान्यं रूपेण वदामि। कवितानाम् एकाधिक अर्थाः सन्ति, न प्रत्येककवितायाः एकः एव अर्थं भवति इति वक्तुं शक्नुमः एव। यथा मेघदूतं भवतु, अन्यकविताविषये न वदामि, केवलं संस्कृतपद्यानां विषये वदामि। मेघदूतं पश्यन्तु अथवा ऋतुसंहारं पश्यन्तु, अत्र एकमेव अर्थः अस्ति, लक्ष्यम् एकमेव अस्ति। ओडियाभाषया चिलिका, तत्र लक्ष्यम् एकमेव अस्ति, अर्थमपि तत्र समानः एव अस्ति, चिलिकाविषये बोधनम्। अतः अयं विकल्पः न भविष्यति एव। परवर्ती विकल्पं पश्यन्तु, कविता सामाजिकविषयाणाम् उपरि दृष्टिपातं करोति, तदपि अत्रैव निहितं भवति, अर्थ एव तदपि निहितं भवति। तथैव कविता भावात्मकविषयान् न स्पृशति, नै भावनाम् अपि सा स्पृशति, अतः अयं विकल्पः अपि न भवति एव। सम्यक् विकल्पः, प्रत्येककवितायाः एकं निश्चितम् अर्थः अस्ति एव। परवर्ती प्रश्नः अस्ति, यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? स्वयम् उत्तरेत्, छात्राय शारीरिकदण्डं स्यात्, छात्रस्य अनुत्तरकारणं ज्ञातुं यतेत्, अन्यान् छात्रान् उत्तरयितुम् आदिशेत्। नाम यदि कश्चन वयं पश्यामः, यथा कक्षासु छात्राः भवन्ति एव, ते छात्राः कदाचित् उत्तराणि वक्तुं न शक्नुवन्ति। यदि उत्तराणि वक्तुं न शक्नुवन्ति तस्मिन् समये अस्माकं किं करणीयं? तत्र वयं स्वयम् उत्तरं वदामः। सिचुवेशन् पश्यन्तु, कीदृशः प्रश्नः। कक्षासु अपि एतादृशी समस्या कदाचित् भवति एव, तस्मिन् समये अस्माकं किं करणीयं? वयं यदि छात्रान् प्रश्नं पृच्छामः, यदि सः उत्तरं न वदति तर्हि वयं वदामः वा? न, समीचीनं नास्ति। छात्राय शारीरिकदण्डं दद्मः वा? इदानीं नाम ये केपि प्राप्तवन्तः अथवा पुरातनशिक्षकाः तथा कुर्वन्ति एव। यदि छात्रः विशृङ्खलितः भवति चेत् तस्मै दण्डं प्रदानं कुर्वन्ति एव। छात्रस्य अनुत्तरकारणं ज्ञातुं यतेत, नाम छात्र यदि उत्तरं वक्तुं न वदति तदर्थं वयं प्रयासं कुर्मः, नाम तस्य कारणं किम् अस्ति। अत्र वदति छात्रस्य अनुत्तरस्य कारणं ज्ञातुं यतेत, इत्युक्ते छात्रः किमर्थं वक्तुं न पारयति तद् ज्ञातुं वयमेव प्रयासं कुर्मः, एतदेव समीचीनम् अस्ति।
अन्यान् छात्रान् उत्तरयितुम् आदिशेत् अन्यान् छात्रानपि वक्तुं नाम वदामः उत्तरं वक्तुं, किन्तु तथा पूर्वम् अस्माकं किं मुख्यं लक्ष्यं किमस्ति, छात्रस्य अनुत्तरस्य कारणं किं तद् अस्माकं ज्ञातव्यमेव। परवर्ती प्रश्नं पश्यामः। प्रतिवेदनं प्रतिवेदनलेखनसमये शिक्षिका छात्रेभ्यः वृत्तपत्रस्थितानि कानिचन प्रतिवेदनानि व्यतरेत्। प्रतिवेदनं पठितुं तदुपरि स्वटिप्पणीं च लेखितुं सा निर्दिशति। अत्र वृत्तपत्रांशं च शिक्षिकया व्यवहृतः स कथ्यते। किञ्चित् प्रश्नः बृहत्काय अस्ति एव। प्रश्नः एवं प्रकारेण अस्ति, लिखितमस्ति प्रतिवेदनलेखन शिक्षणसमये, प्रतिवेदनलेखनम् इत्युक्ते अप्लिकेशन् इति वक्तुं शक्नुमः एव, अप्लिकेशन् यद् भवति तस्य लेखनकाले, तस्य लेखनशिक्षणकाले शिक्षिका छात्रेभ्यः वृत्तपत्रस्थितानि कानिचन प्रतिवेदनानि व्यतरेत्। प्रारम्भिकसमये यदा कदा वयं छात्रान्, यदि भविष्ये वयं शिक्षकः भवामः चेत्, यदि कश्चन वदति चेत् अप्लिकेशन् शिक्षादानप्रदानार्थं, तस्मिन् समये अस्माकं किं करणीयं, प्रारम्भिकसमये तद् अप्लिकेशन् लेखन ज्ञानप्रदानात् पूर्वं प्रारम्भिकसमये तादृशानि कानिचन पत्राणि तेषां कृते दातव्यमेव। पठितुं प्रतिवेदनं पठितुं तदुपरि स्वटिप्पणीं च लेखितुं सा निर्दिशति। काचित् शिक्षिका अस्ति, सा किं करोति, प्रारम्भिकसमये इत्युक्ते अप्लिकेशन् यद् ओडिया भाषायां वयं वदामः छुट्टी दरखास्त, तद् लेखनं स पाठयति। प्रारम्भिकसमये सा किं करोति, कानिचन पत्राणि छात्राणां कृते ददाति, तदुपरान्त एव एकं टिप्पणीं लेखितुमपि सा निर्दिशति। अत्र वृत्तपत्रांशः यः शिक्षिकया व्यवहृत्य सः कथ्यते। नाम एवं प्रकारेण वृत्तपत्रांशः लेखनव्यवस्था किं कथ्यते इति प्रश्नः अस्ति एव। समुचितविकल्पः अत्र अस्ति अध्यापनविधिपद्धतिश्च। नाम एतादृशी पद्धतिः भवति अध्यापनपद्धतिः, टीचिङ्ग् मेथड् एण्ड् स्ट्राटेजी इति उच्यते एव। कथम् अग्रे स्पष्टतां करोमि। शिक्षणसामग्री न भवति, नाम यतोहि पत्राणि एव शिक्षणसामग्री भवन्ति। अत्र यत् अस्ति प्रतिवेदनपत्राणि यानि सन्ति, प्रतिवेदनपत्राणि एतानि किं सन्ति, शिक्षणसामग्र्यः सन्ति एव। एतानि अपि अध्ययनसामग्र्यः अपि सन्ति। अध्यापनवस्तु अपि एतत् सर्वाणि अपि भवन्ति एव, मेटीरियल्स् एव अस्ति एव। अध्यापनविधिपद्धतिश्च, एतत् किम् अस्ति, अध्यापनविधि, पाठनस्य विधिः अस्ति। यत् आरोहपद्धतिः इति वदामः वयं, प्रारम्भिकसमये उदाहरणानि स स्थापयति, कथं लेखनीयं तदर्थम् एकमेकं स ददाति, अनन्तरं पद्धतिं प्रति स आगच्छति, पद्धतिमध्ये लेखनस्य पाठयति। अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः एव, सम्यक् विकल्पः अत्र चतुर्थविकल्पः भवति। परवर्ती प्रश्नं पश्यामः। शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति इति सिद्धान्तः भवेत् कथं रोचते। मह्यं तु सत्यमिति रोचते, किन्तु भवत्सु कथं रोचते तद् भवन्तः अधः उत्तरं लिखन्तु। नाम वस्तुनिष्ठ यदि परीक्षणं वा मूल्याङ्कनं कुर्मः चेत् तेन बहु लाभः भवति। कदाचित् शिक्षकाणां कृते किञ्चित् कष्टं भवति अधिकं प्रश्नं लिखितुम्, अन्यथा तेषां मूल्याङ्कनं तु बहु सरलं भवति। OMR शीट् भवति, तत् केवलं कम्प्यूटर् मध्ये स्थापयतु, स्वयं तस्य उत्तराणि आगच्छति। अतः मह्यं तु सत्यम् इति रोचते एव। परवर्ती प्रश्नं। भारते कति भाषापरिवाराः सन्ति। भारते, अस्माकं भारते कति भाषापरिवाराः सन्ति इति प्रश्नं करोति एव। सम्यक् उत्तरं यदि पश्यामः चेत् अत्र भारते 4 भाषापरिवाराः सन्ति। प्रारम्भिकसमये पश्यन्तु, आर्यभाषा पुनश्च द्राविडभाषा, एवं प्रकारेण भाषावर्गद्वयमस्ति। तत्र भाषाणां विभक्तिः भवति एव। नाम द्राविडभाषा भिन्ना अस्ति, अनन्तरम् आर्यभाषा। आर्यभाषामध्ये कः अस्ति, पूर्वार्य, पश्चिमार्य, अनन्तरम् उत्तरीय आर्य। उत्तरार्यमध्ये एव आगच्छति उत्तरीय आर्यभाषाः सन्ति, हिन्दीभाषा, पुनश्च पूर्वमध्ये आगच्छति ओडिया, बङ्गाली, पुनश्च असमिया इति यद् वदामः वयं। पुनश्च पश्चिमीयभाषावर्गे आगच्छति एव मराठीभाषा यद् वयं वदामः। तथैव द्राविडभाषामध्ये एव तमिल्, तेलुगु, मलयालं, कन्नड, एताः 4 भाषाः सन्ति एव। प्रश्ने यदि भवति भारते कति भाषापरिवाराः सन्ति, 4। पूर्वपश्चिम उत्तर दक्षिणानुगुणं तेषां विभाजनं भवति। दक्षिणं नास्ति, दक्षिणस्थाने द्राविडम् इति वक्तव्यं। द्राविडभाषा अपि 4 भाषाः सन्ति। प्रश्नः अपि एवमपि केषुचित् स्थानेषु भवति,
भारतस्य अष्टम अनुच्छेदे कति भाषाः सन्ति? एतदपि केषुचित् स्थानेषु भवति। एतस्य सम्यक् उत्तरं किमस्ति भवन्तः कमेण्ट् बाक्स् मध्ये अवश्यं लिखन्तु। भारतस्य अष्टम अनुच्छेदे कति भाषाः सन्ति इति। परवर्ती प्रश्नं पश्यन्तु। किं विधेयं भवता यदि छात्रः अननुशासितः? किं विधेयम् इत्युक्ते किं करणीयं? यदि भवतः छात्रः यदि अनुशासनहीनः अस्ति तर्हि भवान् किं करोति वा किं करिष्यति? तद् उदाहरणैः स्पष्टीकरणीयम्। अनुशासनस्य महत्त्वं बोधनीयम्। अनुशासितजनैः प्रेरणा स्वीक्रिया। किमपि नैव करिष्यति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रथमविकल्प एव। यदि छात्रः अननुशासितः भवति इत्युक्ते अनुशासनहीनः भवति, यदि अनुशासनात् बहिर्गच्छति तर्हि तदर्थम् अस्माकं किं करणीयम्? उदाहरणैः स्पष्टीकरणीयम्। अननुशासितः चेत् तस्मिन् उदाहरणे एव स्पष्टीकरणीयं। नाम तत्र विभिन्न अनुशासनस्य महत्त्वं तत्र बोधनीयं। तद् कुत्र आगच्छति? उदाहरणे एव अस्ति। अनुशासनजने प्रेरणा स्वीक्रिय अनुशासितजनानां प्रेरणां प्रदानं करणीयं। तदपि कुत्र आगच्छति? एतदपि उदाहरणे एव आगच्छति। अतः प्रथमविकल्पः एव अत्र स्पष्टं भवति एव। परवर्ती प्रश्नः अस्ति। कस्मिन् भाषाशिक्षणविधौ मातृभाषायाः प्रयोगः कक्षायां निषिद्धः? इत्युक्ते कीदृशकक्षा मध्ये मातृभाषायाः प्रयोगः सम्पूर्णरूपेण निषिद्धः अस्ति? प्रत्यक्षपद्धति पाठयामः चेत् ऑडियो लिङ्गुवल् विधौ पाठयामः चेत् ऑडियो लिङ्ग्वल् यत् मेथोड् अस्ति निमज्जनविधौ यदि पाठयामः चेत् अथवा नैसर्गिकविधौ यदि पाठयामः चेत् अत्र सम्यक् उत्तरं यदि पश्यामः चेत् अत्र समीचीनं उत्तरं भवति ऑडियो लिङ्ग्वल् विधि। इत्युक्ते ऑडियो लिङ्ग्वल् विधि कुत्र चलति? नाम विदेशीभाषायां पाठयामः चेत् अस्मिन् स्थाने ऑडियो लिङ्ग्वल् विधि चलति एव। लिङ्ग्वल् इत्युक्ते भाषायाः विधि। यथा संस्कृतं पाठयामः चेत् फोनेटिक् इति एकं विषयः अस्ति खलु, तत्र सिटि छात्राणाम् एव पुस्तके तद् विषयः अस्ति। संस्कृतज्ञानामपि मध्येपि अस्ति एव। तत्र विदेशे पाठयन्ति संस्कृतं यदा पाठयन्ति तस्मिन् स्थाने प्रत्येकवर्णस्य उच्चारणं पाठयन्ति कथं तस्य भवति इति। अतः अत्र सम्यक् उत्तरं भवति ऑडियो लिङ्ग्वल् विधि यदि पाठयामः चेत् तस्मिन् स्थाने मातृभाषायाः प्रयोगः सम्पूर्णरूपेण निषिद्धः अस्ति एव। प्रत्यक्षविधिः अपि सम्यक् अस्ति, किन्तु ऑडियो लिङ्ग्वल् विधिः यदि नास्ति चेत् तत्र प्रत्यक्षविधिः शुद्धं भवति। अन्यथा अत्र नाम सम्यक् उत्तरम् ऑडियो लिङ्ग्वल् विधिः एव सम्यक् भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अनुशासनहीनतायाः कारणानि कानि भवन्ति? अनुशासनहीनतायाः कानि कारणानि सन्ति? दूषिता शिक्षापद्धतिः, हीन आर्थिकदशा, परिवेश इति एवं प्रकारेण चत्वारः विकल्पाः सन्ति। चतुर्थः अस्ति एतानि सर्वाणि। समीचीनं विकल्पं पश्यामः चेत् अत्र समुचितविकल्पः भवति एतानि सर्वाणि एव। यतोहि दूषिता शिक्षापद्धतिः भवति अथवा परिवेश यदि तथैव अस्ति अथवा हीन आर्थिकदशा भवति चेत् एकः छात्रः सम्पूर्णरूपेण अनुशासनहीनः एव भवति एव। परवर्ती प्रश्नं पश्यामः। दशमप्रश्नः एव अस्ति। भाषाशिक्षणसमये शिक्षकः विज्ञानविषयात् तथा सामाजिकविज्ञानविषयात् उदाहरणानि ददाति। अयं प्रविधिः कथ्यते। इत्युक्ते यदा कदापि वयं भाषां पाठयामः, भाषापाठनसमये एकः शिक्षकः अस्ति, सः किं करोति? विज्ञानात् एकम् उदाहरणम् आनयति, सामाजिकविज्ञानात् एकम् उदाहरणम् आनयति। एतादृशी पद्धतिः कथ्यते। NCF मध्येपि तथैव उल्लिखितम् अस्ति। NCF जानन्ति इति चिन्तयामि। NCF भवतु अथवा NEP भवतु, उभयत्र NEP नेशनल एजुकेशन पॉलिसी 2020 अथवा NCF नेशनल करिकुलम फ्रेमवर्क, उभयत्र समानविषयः उल्लिखितः अस्ति यत् नाम यदा कदापि कश्चन शिक्षकः पाठयति तदा सः किञ्चित् सामाजिकविषयान् अपि योजयतु। यदि केवलं संस्कृतं पाठयति चेत् संस्कृतकक्षा मध्ये कदाचित् उदाहरणानि अपि सामाजिकविज्ञानं स्वीकरोतु, विज्ञानविषयः स्वीकरोतु, एवं प्रकारेण अपि तत्र उल्लिखितः अस्ति। भाषाशिक्षणसमये तथैव शिक्षकः यदि विज्ञानात् अथवा सामाजिकविज्ञानात् एकमेकम् उदाहरणं यदि स्वीकरोति तर्हि अयं पद्धतिः कीदृशी पद्धतिः भवति? विज्ञानभाषाशिक्षणं, साइंस एंड लैंग्वेज टीचिंग, आपाठ्यचर्या विधि इत्युक्ते लैंग्वेज एक्रॉस करिकुलम, टीपीआर अप्रोच, CLT अप्रोच। यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति द्वितीयविकल्पः एव। आपाठ्यचर्या इत्युक्ते लैंग्वेज एक्रॉस करिकुलम इत्युक्ते भाषां पाठयति, तेन सह अपि अन्यं विषयान् किञ्चित् योजयति। अतः यदा कदापि नाम एवं प्रकारेण प्रश्नम् आगच्छति तदा किञ्चित् ध्यानेन द्रष्टव्यं। कदाचित् नामं नीत्वा अपि पृच्छति। यथा
संगीता एका भाषाशिक्षिका अस्ति। सा कक्षायां पाठनकाले उदाहरणानि अपि विज्ञानात् सामाजिकविज्ञानात् आनयति। एतादृशी पद्धतिः कथ्यते। तत्र समीचीनम् उत्तरं भवति अपाठ्यचर्या इति। परवर्ती प्रश्नं पश्यामः। सः आदर्शशिक्षकः भवितुं सम्भवति यस्य धनमस्ति, शिक्षणे रुचिः अस्ति, उपाधयः सन्ति, स्वव्यवहाराः सन्ति। समीचीनं विकल्पं पश्यामः चेत् अत्र द्वयं विकल्पमेव मह्यं समीचीनं लगति। एकं तु शिक्षणे रुचिः अस्ति अथवा द्वितीये भवति स्वव्यवहाराः सन्ति एव, सद्व्यवहारः। किन्तु एतस् उभयोः एव सम्यक् उत्तरं भवति शिक्षणे रुचिः अस्ति। यदि तादृश कश्चन जनः भवति यस्य पाठने रुचिः नास्ति, व्यवहारः उत्तमः अस्ति, तेन कः अपि लाभः नास्ति एव। परवर्ती प्रश्नं पश्यन्तु। भाषा अधिगमविषये संज्ञात्मकपरिप्रेक्ष्यम् एतत् दृढयति यत् भाषा अधिगमप्रक्रियायाम् अशुद्धयः सहजाताः भवन्ति। भाषा अधिगमप्रक्रियायाम् अशुद्धयः सहजाताः भवन्ति। स्वभावनिर्माणप्रक्रिया भाषा अधिगमार्थं सहायिका भवति। संवादानां कण्ठस्थीकरणार्थं पुनः पुनः आवृत्त्यार्थं च शिक्षकः प्रोत्साह्यते। त्रुटीनां शीघ्रातिशीघ्रं संशोधनं करणीयम्, अन्यथा ताः बालानां वृद्धौ स्थिराः भविष्यन्ति। चत्वारविकल्पाः एव सन्ति एव। भाषा अधिगमशिक्षणे संज्ञात्मकपरिप्रेक्ष्यम् एतत् दृढयति। अत्र पश्यामः चेत् अत्र सम्यक् उत्तरं भवति प्रथमविकल्पः एव। किमत्र अस्ति? भाषा अधिगमप्रक्रियायाम् अशुद्धयः सहजाताः भवन्ति। नाम भाषा अधिगमसमये यः अशुद्धः आगच्छन्ति, अशुद्धता भवति अस्माकं, तद् शुद्धतया साकमेव सृष्टिः भवति, जन्मतः एव शनैः आगच्छति। यदि अशुद्धं भवति, यथा अस्माकम् अधिगमः भवति तथैव अस्माकम् अशुद्धतामपि दूरं भवति, कदाचित् अशुद्धतामपि वर्धनं भवति एव। नाम यथा वदन्ति जनाः अपि, यावत्पर्यन्तं वयम् असफलाः न भवामः तावत्पर्यन्तं वयं सफलम् इति न जानीमः एव। सफलं वयं तदा भविष्यामः यदा वयं वारं वारम् असफलं भवामः। कश्चन असफलजनः एव भविष्ये सफलं भवति। तथैव भाषा अधिगमप्रक्रियायाम् अशुद्धयः सहजाताः भवन्ति एव, अत्र संशयः नास्ति एव। परवर्ती प्रश्नं पश्यन्तु। शिक्षायाः प्रमुखम् अङ्गं किं? पाठ्यक्रमः, धनं, विद्यार्थी, विद्यालयः। सम्यक् उत्तरं यदि अत्र पश्यन्ति तत्र धनमिति विषयं नाम त्यक्त्वा अन्य कोऽपि विकल्पः, अन्ये सर्वे विकल्पाः भवितुम् अर्हन्ति। पश्यामः चेत् अत्र सम्यक् उत्तरम् अत्र भवति पाठ्यक्रमः इति। पाठ्यक्रमः एव अस्माकं प्रमुखं, शिक्षायाः प्रमुखम् अङ्गः भवति एव। परवर्ती विकल्पः अस्ति विद्यार्थीनां कार्यनिष्पादने दुर्बलतायाः कारणं ज्ञातुं शिक्षिका एकस्याः परीक्षायाः प्रस्तुतिं करोति, सा परीक्षा कथ्यते। इत्युक्ते छात्राणां दुर्बलतायाः कारणं ज्ञातुं, छात्राः कियत् पठितवन्तः, तेषां ज्ञानं कियत् अभवत् इत्यादि विषयं ज्ञातुं सा शिक्षिका किं करोति? एकस्याः परीक्षायाः आयोजनं करोति, सा परीक्षा कथ्यते। सा कीदृशी परीक्षा भवति इति प्रश्नम् अत्र करोति एव। दक्षतापरीक्षा इत्युक्ते यदस्ति निदानात्मकपरीक्षा, पुनश्च उपलब्धिपरीक्षा, योगात्मकपरीक्षा। परीक्षाणां चतुर्णां विधीनां विषये अत्र उल्लिखितः अस्ति। भवन्तः सम्यक् रूपेण अपि द्रष्टुमपि अर्हन्ति एव। दक्षतापरीक्षा, निदानात्मकपरीक्षा, उपलब्धिपरीक्षा, योगात्मकपरीक्षा। छात्राणां दुर्बलताः ज्ञातुं यदि शिक्षिका परीक्षा करोति चेत् तादृशी परीक्षा भवति निदानात्मकपरीक्षा। उपचार पुनश्च निदानात्मक एवं एकं विषयमपि अस्ति अस्माकं शिक्षामनोविज्ञाने, तं विषयमपि समादृत्य अपि वीडियो निर्माणं कुर्मः एव। एतादृशी व्यवस्था भवति निदानात्मकपरीक्षा इति। छात्राणां यत्र यत्र समस्या भवति तेषां समस्यानां समाधानमेव उच्यते निदानात्मकपरीक्षा। परवर्ती प्रश्नः अस्ति एव शिक्षायाः मुख्यं कार्यं किम्? अस्माकं शिक्षायाः मुख्यं कार्यं किं भवति? उपाधिप्रदानं, चरित्रनिर्माणम्, अग्रिमकक्षायाः प्रवेशः, न किमपि। सम्यक् विकल्पं यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति अग्रिमकक्षा प्रवेशः इति। परवर्ती प्रश्नः अस्ति भाषापरीक्षायाः उत्तराणि दृष्ट्वा षष्ठकक्षायाः शिक्षिका अवगच्छति यत् छात्राणां प्रदर्शनं समीचीनं नास्ति। अनन्तरं सा अन्यस्याः परीक्षायाः रचनां कृत्वा तां नियोजयति। एवं प्रकारकपरीक्षा कथ्यते। इत्युक्ते एकवारं परीक्षा एका शिक्षिका अस्ति, एका किं करोति, सा शिक्षिका अस्ति, षष्ठीकक्षा छात्राणां सा किं करोति, उत्तरपुस्तिकायां मूल्याङ्कनं करोति। इदानीं पश्यति छात्राणां प्रदर्शनं समीचीनं नास्ति, अतः सा किं करोति, पुनश्च तेषां परीक्षां कारयति एव।
एतादृशी परीक्षा किं कथ्यते इति उच्यते एव। अत्र प्रश्नः अस्ति। अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति फॉर्मेटिव टेस्ट रचनात्मकपरीक्षा इति। सम्यक् विकल्पः अत्र भवति रचनात्मक फॉर्मेटिव टेस्ट करोति यत् कदापि मध्ये कदाचित् मासे अपि भवितुम् अर्हति, सप्ताहे अपि भवितुम् अर्हति। अत्र सम्यक् विकल्पः अत्र रचनात्मकपरीक्षा वा फॉर्मेटिव टेस्ट इति उच्यते एव। कदाचित् सम्मेटिव वयं कुर्मः, वार्षिकपरीक्षा भवति, तत्र छात्राणाम् उत्तमाङ्काः न आगच्छति, तदा शिक्षकः पुनश्च द्वितीयवारम् एका परीक्षायाः आयोजनं करोति, यद् भवति रचनात्मकपरीक्षा अथवा फॉर्मेटिव टेस्ट इति। सम्यक् विकल्पः प्रथमः एव भवति एव। फॉर्मेटिव टेस्ट मध्ये उभय नाम परीक्षा शिक्षक-छात्रकेन्द्रिता एव भवति एव। परवर्ती प्रश्नः अस्ति शिक्षकः कीदृशः भवेत्? राजनीतिज्ञः, स्वार्थसम्पादकः, सामान्यकर्मचारी, ज्ञानवान्। सम्यक् उत्तरं यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। समुचितविकल्पः ज्ञानवान् भवेत् एव। अध्यापकः एकः ज्ञानवान् भवेत् एव। परवर्ती प्रश्नः अस्ति एव काचित् भाषाशिक्षिका एकां कक्षां पाठयित्वा स्वदैनन्दिन्यां लिखति। छात्रैव भाषाक्रीडा बहु अरोचत इति। ते तासां क्रीडायां सक्रियं भागं गृहीतवन्तः, परन्तु तृतीयसमूहे अपेक्षितं प्रतिफलं न प्राप्तवान्। एतत् उदाहरणम् अस्ति तस्य। इत्युक्ते यथा वयं मूल्याङ्कनं कुर्मः, अस्माकं कक्षायां मूल्याङ्कनं कुर्मः खलु, तदेव अस्ति किं मूल्याङ्कनं यदा कुर्मः तदा किं वयं स्थापयामः, एकादृशी कक्षा आसीत्, तत्र अस्माकं किं नाम वयं तु कक्षायां पाठनात् परं वयं छात्राणां मूल्याङ्कनं कुर्मः, कः छात्रः सम्यक् वदति, कति छात्राः उत्तीर्णवन्तः, एतत् सर्वं पश्यामः एव। अतः एतादृशी परीक्षा उच्यते, एतादृशी उदाहरणं भवति। अत्र पश्यामः चेत् तत्र चतुर्विकल्पाः सन्ति आकलनस्य, उपाख्यानात्मकवृत्तस्य, परावर्तकचिन्तनस्य, निरीक्षणस्य। निरीक्षणं तु अन्य कश्चन करोति, न तु स्वयं शिक्षकः करोति। अतः सम्यक् विकल्पः अत्र भवति रिफ्लेक्टिव् थिङ्किङ्ग् परावर्तकचिन्तनस्य इति। कक्षायां समीचीनवातावरणं कदा निर्मितं भवति? यदा छात्रः शिक्षकेभ्यः बिभेति, शिक्षकात् यदि छात्रः भयं करोति चेत् तत्र वा, यदा शिक्षकाः सम्यक् पाठयन्ति, यदा छात्राः शान्ताः भवन्ति, यदा छात्रः स्वतन्त्रः भवति। अत्र समुचितविकल्पः भवति यदा शिक्षकाः सम्यक् पाठयन्ति। शिक्षकः सम्यक् पाठयति चेत् तत्र वातावरणमपि उत्तममेव निर्माणं भवति एव। परवर्ती प्रश्नः अस्ति एकः प्रभावी भाषाशिक्षकः कीदृशः भवेत्? कश्चन प्रभावी भाषाशिक्षकः कीदृशः भवेत्? पाठ्यपुस्तकस्य समस्तप्रश्नानाम् उत्तराणि छात्रान् अधिगमयति, पाठ्यपुस्तकस्य उपयोगं करिष्यति, तथैव पाठ्यपुस्तकात् बहिः अपि गमिष्यति, तेषां प्रश्नपत्राणां निर्माणं करिष्यति यानि पाठ्यपुस्तक आधारितानि एव सन्ति, निर्धारितपाठ्यपुस्तकात् बहिः न गमिष्यति। पश्यन्तु पाठ्यपुस्तकस्य समस्तप्रश्नानाम् उत्तराणि छात्रान् अधिगमिष्यति, केवलं पाठ्यपुस्तके यानि यानि सन्ति तानेव अभ्यासं कारयिष्यति कदापि न भवति। अन्तिमविकल्पम् एकवारमपि पश्यतु निर्धारितपाठ्यपुस्तकात् बहिः न गमिष्यति, बहिर्न गच्छति चेत् अपि समस्या अस्ति, अतः प्रथम पुनश्च चतुर्थं न भवति एव। द्वितीयविकल्पं पश्यन्तु पाठ्यपुस्तकस्य उपयोगं करिष्यति, तथैव पाठ्यपुस्तकात् बहिरपि गमिष्यति, नाम पाठ्यपुस्तकस्य तु व्यवहारं करोति एव, पुनश्च पाठ्यपुस्तकः सामान्यरूपेण बहिरपि गच्छति। तथैव तृतीयं विकल्पं पश्यतु तेषां प्रश्नपत्राणां निर्माणं करिष्यति यानि पाठ्यपुस्तक आधारितानि एव सन्ति। अत्र भवन्तः द्रष्टुमर्हन्ति द्वितीय अथवा तृतीयविकल्पः एव सम्यक् भवितुमर्हति, किन्तु अत्र सम्यक् विकल्पः भवति तृतीयविकल्पः एव। किमर्थं नाम तेषां प्रश्नपत्राणां निर्माणं करणीयं ये प्रश्नाः पुस्तकयुक्ताः सन्ति। यतोहि कदाचित् वयम् अस्माकं पाठनकाले बहिः पुस्तकात् बहिः किञ्चित् गच्छामः एव, किन्तु तस्मात् यदि प्रश्नान् यदि वयं कारयामः चेत् तत्र समस्या अस्ति एव। अतः उत्तमः एकः शिक्षकः प्रभावी भाषाशिक्षकः प्रश्नपत्राणां निर्माणं सर्वदा पाठ्यपुस्तकीय आधार्य एव भवेत् एव। परवर्ती प्रश्नं छात्राः कान् गुणान् वीक्ष्य अध्यापकं सम्मानयन्ति? छात्राः शिक्षकस्य कान् गुणान् दृष्ट्वा एव सम्मानप्रदानं कुर्वन्ति। समयपालनं, निष्पक्षव्यवहारः, कर्तव्यनिष्ठा, सर्वदा क्रीडार्थं यः प्रेषयति। समुचित अत्र विकल्पं यदि पश्यामः चेत् सर्वे छात्राः कदा एव भवतः कृते सम्मानं प्रदास्यन्ति? तत्र समुचित उत्तरं भवति निष्पक्षव्यवहारः इति। यदि अस्माकं व्यवहारः सम्यक् भवति, सर्वैः छात्रैः सह यदि समानरूपेण यदि वयं व्यवहरामः तर्हि नाम छात्राः सर्वेषां कृते एव किं कुर्वन्ति? सम्मानप्रदानं कुर्वन्ति, अथवा छात्राः शिक्षकाणां कृते सम्मानप्रदानं कुर्वन्ति एव।
परवर्ती प्रश्न अस्ति भाषा अधिगमार्थं किं सर्वाधिकं महत्त्वपूर्णं। भाषा अधिगमनिमित्तं सर्वाधिकं महत्त्वपूर्णं किम् अस्ति। पाठ्यपुस्तकम्, अतिरिक्तपठनसामग्री, बालसाहित्यम्, अभ्यासप्रपत्रम् इति। पश्यन्तु, बालसाहित्यं लघुबालानां शिशूनां कृते आवश्यकं भवति, न तु सर्वेषां कृते। तथैव अभ्यासप्रपत्रम् अपि पाठ्यपुस्तकस्य अन्तर्गते भवति एव। अतः अभ्यासप्रपत्रं पाठ्यपुस्तके अन्तर्गते अस्ति। अतिरिक्तपठनसामग्री एतदपि सम्यक् भवति, किन्तु अत्र प्रश्नं किम् अस्ति, भाषा अधिगमार्थं सर्वाधिकं महत्त्वपूर्णं। यदि पाठ्यपुस्तकम् अस्माकं समीपे नास्ति, किन्तु अतिरिक्तपठनसामग्री स्वीकृत्य गच्छामः चेत् छात्राणाम् अवबोधनं भविष्यति वा? कदापि न। अतः अत्र समुचितविकल्पः भवति एव पाठ्यपुस्तकमेव। पाठ्यपुस्तकेन सह कस्य आवश्यकता अस्ति इति पृच्छति चेत् तस्मिन् स्थाने वयम् अतिरिक्तपठनसामग्री इति स्थापयितुं शक्नुमः एव। परवर्ती प्रश्नं पश्यन्तु। कक्षायाम् अध्यापनसमये शिक्षकाः कुत्र अवधानं दद्युः। विषयेषु, स्वकार्येषु, मन्दबुद्धिछात्रेषु, सर्वेषु अपि छात्रेषु। नाम शिक्षकस्य कार्यं किमेव, कक्षा चालयति, कक्षां पाठयति, तस्मिन् स्थाने शिक्षकस्य किं कार्यमेव अस्ति। अत्र सम्यक् उत्तरमस्ति, सर्वेषु अपि छात्रेषु एव ध्यानं दातव्यं। कक्षायाम् अध्यापनसमये शिक्षकः कुत्र ध्यानं दातव्यं, सर्वेषु अपि छात्रेषु ध्यानं दातव्यमेव। यदा सर्वेषां विकासः भविष्यति, सर्वेषु विषयेषु कथं तत्र प्रवेशः भविष्यति, सर्वेषु अपि छात्रेषु ध्यानं दातव्यं। परवर्ती प्रश्नः अस्ति, किं विद्यार्थीषु सर्जनशीलतां प्रोत्साहयिष्यति। परीक्षायाम् उत्तमगुणान् प्राप्तुं विद्यार्थिभ्यः विशेषप्रशिक्षणं, अनुभवानुसारं स्वतन्त्रतया लेखितुम् अवसरप्रदानं, नैतिककथानां पठनार्थं लेखनार्थं च छात्रेभ्यः निर्देशः, अधिगमे रुचि जनयितुं छात्रेभ्यः निर्देशः। चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति प्रायः कमेण्ट् बाक्स् मध्ये अपि लिखन्तु एव। किं विद्यार्थीषु सर्जनशीलता इत्युक्ते रचनात्मककौशलस्य विकासं करोति एव। सम्यक् विकल्पः अत्र द्वितीयः भवति, यतोहि सर्जनशीलतायाः विकासः कदा भवति, यदा वयं किं कुर्मः, छात्राणां कृते स्वतन्त्रतारूपेण वदामः। भवन्तः यत्किमपि जानन्ति स्वानुभवानुगुणं लिखन्तु इति। अतः लेखनकौशलस्य अन्तिमे एव आगच्छति एव लेखने सह सिद्धहस्ततां प्राप्तवान् इति कदा वदामः, यदा सः स्वतन्त्रतया किमपि लेखितुं प्राप्नोति, तस्मिन् काले एव तस्य विकासः भवति इति वयं वक्तुं पारयामः एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। विचारसम्प्रेषणे प्रमुखः अस्ति, अस्माकं विचारस्य सम्प्रेषणार्थं प्रमुखः अङ्गः कः भवति। सम्यक् उत्तरं भवति अत्र दृश्यश्रव्य उपकरणानि वा, एतत् सर्वमपि वा, उच्चैकथनं वा, मधुरा सरला भाषा च। अत्र समुचितविकल्पः भवति एव चतुर्थविकल्पः, मधुरसरलभाषा च। मधुरभाषा पुनश्च सरलभाषा अस्ति चेत् तेन एव अस्माकं विषयसम्प्रेषणं सम्यक्तया भवति। भाषायां मनप्रतिचित्रणं, माइंड मैपिंग नाम किम्। एकस्य मनसः चित्राङ्कनं, कथागतायाः कवितागतायाः भूमेः मानचित्रम्, एकस्य साहसिककार्यस्य कार्ययोजना तथा तस्य निवेदनं कर्तुं छात्रेभ्यः निर्देशः, नूतनविचाराणां बोधार्थं सज्जनार्थं तथा च तेषां सम्बन्धस्थापनार्थं छात्रेभ्यः अवसरप्रदानं। चत्वारः विकल्पाः सन्ति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मनः प्रतिचित्रणम् इत्युक्ते माइंड मैपिंग नाम किमेव। भाषायाः मनप्रतिचित्रणम् इत्युक्ते किं भवति एव। समीचीनम् अत्र उत्तरं भवति एव, कथागतायाः अथवा कवितागतायाः भूमेः मानचित्रस्य अङ्कनं। छात्राणां माइंड मैपिंग वयं कर्तुं कदा शक्नुमः, यदा वयं एकं कथाम् अथवा कवितां वदामः, तदनुगुणम् एव तस्य चित्रणं कर्तुं यदि तेषां कृते वदामः चेत् तेन एव छात्राणां वयं चिन्तनं कियत् अस्ति, तस्य मनः कीदृशमस्ति एतस्मिन् विषये वयं ज्ञातुं पारयामः एव। परवर्ती प्रश्नः अस्ति, छात्रहितसम्पादने कस्य अधिकं महत्त्वं भवति। छात्रस्य हितसम्पादनार्थं कस्य अधिकं महत्त्वं भवति। समुचितविकल्पः अत्र भवति एव योग्यशिक्षकस्य एव। योग्यशिक्षकः एव कस्यचित् छात्रस्य नाम छात्रस्य हितं सम्पादयितुमेव शक्नोति। परवर्ती प्रश्नः अस्ति, लेखनकौशलविकासक्रमे किं सर्वाधिकं महत्त्वपूर्णं। लेखनकौशलस्य विकासं यदि कुर्मः चेत् तत्र सर्वाधिकं मुख्यं कस्य भवति एव, सर्वाधिकं महत्त्वपूर्णं कस्य भवति। सुन्दरहस्ताक्षरे लेखनं, शुद्धवर्तन्याप्रयोगः, पदत्तसंवादानां प्रयोगेण सह लेखनं निर्देशानां पालनं च,
लेखने भवतां मतानां विचाराणाम् अनुभवानां च अभिव्यक्ति एव। एकवारं पुनश्च पश्यन्तु। सुन्दरहस्ताक्षरे लेखनम् इत्युक्ते लेखनकौशल्यस्य विकासार्थं सर्वाधिकमहत्त्वपूर्णं किमस्ति? सुन्दरहस्ताक्षरे लेखनम् अथवा शुद्धवर्तन्यः प्रयोगम् अथवा प्रदत्तसंवादानां प्रयोगेण सह लेखननिर्देशानां पालनम् अथवा लेखने भवतां मतानां विचाराणाम् अनुभवानां च अभिव्यक्ति। नाम लेखनकौशलस्य विकासार्थं नाम सर्वोत्तमकार्यं भवति। नाम लेखनार्थं वयं तु वदामः, किन्तु तत्र अस्माकं वक्तव्यं यत् मतमस्ति अथवा विचारमस्ति, यत् अनुभवमस्ति तदेव स्वमातृभाषया लिखतु इति वदामः चेत् तेन छात्राणां लेखनकौशलस्य विकासः भवति एव। परवर्ती प्रश्नः अस्ति, स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः किं करोति? विभिन्नान् प्रश्नान् पृच्छति, उदाहरणदृष्टान्तादिकम् अनुसरेत्, वरिष्ठछात्रै वाचयेत्, कठिनशब्दानाम् अवलम्ब्य पाठयेत्। नाम स्वविचारान् बोधगम्यान् कर्तुं छात्रः शिक्षकः यत् चिन्तयित्वा आगतवान् तत् पाठयितुं सः इच्छति, तस्मिन् स्थाने तस्य किं करणीयम्? अत्र समुचितविकल्पः भवति उदाहरणदृष्टान्त आदिकं माध्यमेनैव स्वविषयं सः बोधयितुं शक्नोति एव। यथा अहं महानदीविषये पाठयामि, अतः महानदीविषये कथं छात्राणां बोधगम्य भविष्यति? तदर्थम् उदाहरणानि स्थापयामि, दृष्टान्तकथा स्थापयामि चेत् छात्राणां तेन अवगमनम् एव भवति एव, बोधगम्यपि भवति। परवर्ती प्रश्नः अस्ति, अन्तिमप्रश्नः एव वर्तते, विद्यार्थिना आनन्दार्थं पठनं सामान्यपठनकौशलविकासः यस्मिन् पठने उद्देश्यमस्ति तत् पठनं कथ्यते। एकवारं पुनश्च पठामि, प्रश्नम् एकवारं पश्यन्तु। विद्यार्थिना आनन्दार्थं पठनं सामान्यपठनकौशलविकासः च यस्मिन् पठने उद्देश्यम् अस्ति। नाम यस्मिन् पठने विद्यार्थिनाम् आनन्दार्थं भवति, पुनश्च सामान्यपठनकौशलस्य विकासः अपि भवति। नाम तादृशं पठनस्य नाम किं कथ्यते? गम्भीरपठनं, व्यापकपठनं, प्राक्पठनं, पुनश्च पोस्ट रीडिङ्ग् इत्युक्ते पश्चात् पठनम्। एकवारम् आनन्दार्थं पठति, पुनश्च सामान्यकौशलस्य विकासं पुनरेकवारं पठति, अतः एतद् भवति पोस्ट रीडिङ्ग् इति। अत्र सम्यक् उत्तरं भवति पोस्ट रीडिङ्ग् इति। नाम छात्राणां विकासार्थं शिक्षकः प्रारम्भिकसमये तेषाम् आनन्दार्थं सामान्यरूपेण पठति, अनन्तरं सामान्यपठनकौशलस्य विकासम् अपि कर्तुमपि सः पुनरेकवारं तस्य रिपीट् करोति चेत् तत्र भवति पश्चात् पठनम् इति, पोस्ट रीडिङ्ग् इति उच्यते। मित्राणि, एते एव अद्यतन केचन प्रश्नाः आसन्, येषां सम्पर्के सामान्यरूपेण चर्चां कृतवन्तः। पुनः मिलामः आगामी सत्रे, तावत् पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। नमस्कार मित्राणि, शुभसन्ध्या। OSST